प्रिय बालकाः नमस्कारः। अत्र संस्कृतकक्षायां भवतां सर्वेषां स्वागतम्। अहम् अग्निमित्रशास्त्री, मया सह वर्तते कृपाशंकर जाट महोदय। प्रिय छात्राः, अद्य वयं षष्ठीकक्षायाः सप्तदशं पाठं पठिष्यामः। वृक्षाणां कर्तनं पापम्। अस्मिन् पाठे पर्यावरण संरक्षणाय कथितं वर्तते। पर्यावरण चेतना जागृताय एषः पाठः अस्ति। छात्राः, सर्वप्रथमम् आगच्छ वयं विचारं कुर्मः यत् पर्यावरणं किं भवति। अस्मान् परितः यत् आवरणं भवति तत् पर्यावरणं भवति। अर्थात् अस्माकं परितः इति चारों ओर यत् आवरणं, यत् वातावरणम् अस्ति तत् पर्यावरणं कथ्यते। पर्यावरणस्य पञ्च तत्त्वानि भवन्ति: पृथ्वी, जलं, तेजः, वायुः, आकाशश्च। बालकाः, एतैः पञ्चतत्त्वैः अस्माकं सृष्टेः निर्माणम् अभवत्। अस्माकं परितः एते पञ्चतत्त्वा एव सन्ति। यथा मातुः अंके शिशुः सुरक्षितः तिष्ठति, तथैव तत्रस्थ पर्यावरणस्य मध्ये वयमपि सुरक्षिताः। अद्य मानवाः स्वार्थवशात् प्रकृतेः दोहनं कुर्वन्ति, पर्यावरणं च दूषयन्ति। अर्थात् वर्तमानकाले मनुष्य स्वकीयकार्यवशात् स्वार्थवशात् प्रकृतेः दोहनं कुर्वन्ति। वाहन, कल, यन्त्रादिभिः पर्यावरणं च प्रदूषयन्ति। अतः अस्माकं प्रथमं कर्तव्यमस्ति यत् वयं पर्यावरणस्य संरक्षणं कुर्मः, पर्यावरणं शुद्धं कुर्मः, पर्यावरणं न प्रदूषयेम। एतदर्थं पर्यावरण संरक्षणाय प्रकृतिः संरक्षणीया। अर्थात् यदि वयं पर्यावरण संरक्षणं कर्तुम् इच्छामः तर्हि प्रकृतेः संरक्षणम् अस्माभिः करणीया भविष्यति। पर्यावरण संरक्षणाय सर्वप्रथमं वृक्षाः आरोपणीयाः। यतोहि वृक्षाः शुद्धं प्राणवायुं ददति, अशुद्धं वायुं च नाशयन्ति। वृक्षाः कार्बन युक्तं अशुद्धं वायुं स्वकीय श्वसन प्रक्रियायां प्रयोगं कुर्वन्ति। तस्मात् अशुद्ध वायु नश्यति, पर्यावरणं शुद्धं भवति। तथा च ते स्वकीय श्वसन प्रक्रियायां प्राणवायुं त्यजन्ति। अतः पर्यावरण संरक्षणाय वृक्षाणां रोपणं सर्वोत्तमं सर्वश्रेष्ठम् उपायम् अस्ति। एतदतिरिक्तं वृक्षाः अस्मभ्यं फलानि, पुष्पाणि, काष्ठानि, वस्त्राणि च ददति। भवन्तः जानन्ति एव, सर्वे पादपाः लाभप्रदायकाः सन्ति। पर्यावरणे ये वृक्षाणि सन्ति, पादपाः सन्ति, लता इत्यादयः सन्ति, ते अस्माकं कृते सर्वे लाभदायकाः भवन्ति। यथा तुलसीदलं, तुलसीपत्रं,
ज्वर औषधि रूपेण प्रयुज्यते। आयुर्वेद शास्त्रे तुलसी पादपस्य माहात्म्यं प्रकटितं यत्र तुलसी तत्र तीर्थम, अर्थात यथा तुलसी पादपम अस्माकं कृते एतावत् उपयोगी वर्तते यत् तस्य तुलना तीर्थेन सह अभवत्। अत्र एकं श्लोकं वर्तते, तुलसी कानने चैव गृहे यस्यावतिष्ठते तद्गृहं तीर्थमित्याहो नायान्ति यमकिङ्कराः। अस्य श्लोकस्य छात्राः एषः भावः यत् यस्य जनस्य गृहे तुलसी पादपः भवति तद्गृहं तीर्थं भवति, तथा च न आयान्ति यमकिङ्करा, अर्थात तत्र यमकिङ्करा यमराजस्य दूताः न आगच्छन्ति। अर्थात अस्य अयं भावः यत् यस्य गृहे तुलसी पादपः भवति, यः तुलसीदलं सेवते प्रतिदिनं नियमितरूपेण, सः स्वस्थः भवति, तस्य रोग प्रतिरोधक क्षमता अधिकं भवति। एतदर्थं तत्र कदापि रोगाणि न भवन्ति, अतः एव उक्तं नायान्ति यमकिङ्करा। अतः युष्माभिः विद्यालय प्राङ्गणे प्रतिवेशे गृहे च वृक्षाः पादपा च आरोपणीयाः। श्लोके अपि वृक्षाणाम् आरोपण विषये उक्तं वर्तते, तारयेद् वृक्षरोपी तु तस्माद् वृक्षान् प्ररोपयेत् तस्य पुत्रा भवन्त्येव पादपा नात्र संशयः। छायाम् अन्यस्य कुर्वन्ति तिष्ठन्ति स्वयम् आतपे फलान्यपि परार्थाय वृक्षा सत्पुरुषा इव। एतयोः उभयोः श्लोकयोः भावार्थः वर्तते यत् वृक्षरोपी तु तारयेद्, यह वृक्षरोपी भवति, वृक्षाणां रोपणं करोति, तं तारयेद्, तं जनं तारयेत्, अर्थात संसार सागरात् पारं नयति। अस्मात् कारणात् वृक्षान् प्ररोपयेत्, अर्थात वृक्षाणां रोपणं कर्तव्यम्। यह वृक्ष रोपणं करोति तस्य पुत्रा भवन्ति, पादपः तस्य पुत्रा इव भवन्ति। अर्थात यथा पुत्राणां वर्धनम् अस्माभिः क्रियते, यथा कोऽपि जनः पुत्राणां लालनं पालनं वर्धनं करोति, तथैव पुत्रवत् पादपानां वृक्षाणां रोपणं कर्तव्यं। तत्पश्चात् तेषां वर्धनं जलसिञ्चनेन, तत्र उर्वरक प्रदानेन तेषां वृक्षाणां वर्धनं कर्तव्यं, संरक्षणं कर्तव्यम्। अर्थात कोऽपि जनः आरोहितं पादपं न त्रोटयेत्, एतदपि ध्यानं दातव्यम्। नात्र संशयः, एतद्विषये संशयः नास्ति। यः पुत्र इव पादपानां वर्धनं संरक्षणं करोति स अस्मात् संसार सागरात् पारं भवति। द्वितीय श्लोके उक्तं वर्तते, वृक्षा सत्पुरुषा इव, अर्थात वृक्षा सज्जनाः वत् भवन्ति। यथा सत्पुरुषा सर्वेषां जनानाम् उपकारं कुर्वन्ति, तथैव वृक्षा अपि अन्येषां जनानाम् उपकारं कुर्वन्ति। यथा छायाम् अन्यस्य कुर्वन्ति, स्वयं आतपे ग्रीष्मे तिष्ठति, परम अन्येषां कृते छायां कुर्वन्ति। फलान्यपि वृक्षा परार्थाय ददति, अतः वृक्षा सत्पुरुषा सज्जना इव भवन्ति। अतः बालकाः, युष्माभिः वृक्षाणाम् आरोपणं कर्तव्यम्। वृक्षाणाम् अस्माकं कृते हितकारकाः भवन्ति। यत् कथं
अश्वत्थ, वट, निम्बादि ये वृक्षाः सन्ति ते हितकारकाः। अर्थात ये वृक्षा अस्माकं कृते बहूनि वस्तूनि ददति, अस्मात् ते अस्माकं कृते हितकारकाः। हवन कर्मणि सुगंधयुक्त औषधिभिः पर्यावरणं सुगंधमयं भवति। पर्यावरण संरक्षणाय द्वितीयम् उपायम् एषः अस्ति यत् हवनं कर्तव्यं, यज्ञं कर्तव्यं। यज्ञ कर्मणा, हवन कर्मणा सुगंधयुक्त औषधिभिः यत् आहुति यज्ञ कुंडे दीयते तत्र तेन वातावरणं शुद्धं भवति, सुगंधमयं भवति। अतः पर्यावरण संरक्षणाय द्वितीयः उपायः अस्ति हवन कर्म, यज्ञ कर्म। अस्माकं ये पूर्वजा ऋषयः महर्षयः आसन् ते प्रतिदिनं यज्ञं कुर्वन्ति स्म। वृक्षाः प्राणवायुम् अपि ददति, अतः मानवहिताय प्रकृतेः लाभाय च सर्वैः वृक्षारोपणं करणीयम्। उक्तमपि 10 कूपसमवापि 10 वापि समो हृदः 10 हृदः समः पुत्र 10 पुत्र समो द्रुमः। प्रिय छात्राः, अस्मिन् श्लोके वृक्षाणां महत्त्वं विषये उक्तं वर्तते यत् 10 संख्यात्मक कूप समानं वापी भवति। वापी बावड़ी अर्थात एका वापी 10 कूप समा भवति। 10 वापी समो हृदय, हृदय तडागः सरोवरः। एकः तडागः 10 वापी समो समानः भवति। अर्थात एका वापी 10 कूपात् अधिकं भवति। हृदय सरोवरः 10 वाप्याधिकः भवति। तथैव 10 हृदय समः पुत्रः, यह पुत्रः भवति स 10 हृदय समः अर्थात 10 सरोवराणां समः भवति, तुल्यः भवति। किंतु द्रुमः अर्थात वृक्षः 10 पुत्र समः 10 पुत्र समः भवति, समानं भवति। अर्थात द्रुमाणां वृक्षाणां महत्त्वं 10 पुत्रात् अधिकं वर्तते। कोऽपि जनः कस्यपि जनस्य 10 पुत्रः भवेत् स तथैव 10 पुत्रवत् द्रुमः वृक्षः भवति। अतः पर्यावरण संरक्षणाय अस्माकम् इदं कर्तव्यमस्ति यद् वयं स्वयं वृक्षारोपणं कुर्मः, अन्यान् च वृक्षारोपणार्थं तद् संरक्षणार्थं च प्रेरयेमः। छात्राः, अनेन पाठेन भवन्तः अवगन्तं यत् पर्यावरण संरक्षणम् अस्माकं कर्तव्यमस्ति। तस्य कृते वृक्षाणां रोपणं भवेत्, यज्ञकर्म भवेत्, तेन वातावरणं सुगन्धमयं भवेत्। तथा च अस्माकम् एतदपि कर्तव्यमस्ति यद् वयम् अन्यान् वृक्षरोपणार्थं प्रेरयामः। अस्तु, धन्यवादः।